ನಮಸ್ಕಾರ ಎಲ್ರಿಗೂ. ಶ್ರೀ ರಾಘವೇಂದ್ರ ಕವಚ ಅನ್ನುವ ಸ್ತೋತ್ರದಿಂದ 3 ಸಾಲಿನ ಮಂತ್ರವನ್ನು ಇಂದು ನಾನು ಜಪಿಸಿದ್ದೇನೆ. ಈ ಮಂತ್ರವು ತುಂಬ ಅಂದರೆ ತುಂಬ ಅಪರೂಪಕ್ಕೆ ಸಿಗುವ ಮಂತ್ರ ಹಾಗೂ ಶಕ್ತಿಶಾಲಿಯಾದ ಮಂತ್ರ. ಈ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಕೇಳಿದ್ರೆ ಈ ಮಂತ್ರ ಕವಚದ ರೀತಿ ರಕ್ಷಣೆ ಕೊಡುತ್ತದೆ, ಪಾಪನಾಶ ಮಾಡುತ್ತದೆ, ಸರ್ವವ್ಯಾಧಿ ಅಂದರೆ ಎಲ್ಲ ರೋಗಗಳನ್ನು ಗುಣಮುಖ ಮಾಡುತ್ತದೆ. ಜೊತೆಗೆ ತಕ್ಷಣ ಪುಣ್ಯವೃದ್ಧಿಯಾಗುತ್ತದೆ, ಜೀವನ ಪಾವನವಾಗುತ್ತದೆ. ಭಕ್ತರು ಪೂರ್ಣಾಯುವನ್ನು ಯಾವುದೇ ಮೃತ್ಯುಕಂಟಕವಿಲ್ಲದೆ ಬದುಕುತ್ತಾರೆ, ಸಕಲೈಶ್ವರ್ಯ ದೊರೆಯುತ್ತದೆ ಹಾಗೂ ಭಕ್ತಿ ಮತ್ತು ಜ್ಞಾನ ಅಭಿವೃದ್ಧಿಯಾಗುತ್ತದೆ. ಮಂತ್ರ ಕೇಳುವ ಮೊದಲು ಗುರು ರಾಘವೇಂದ್ರರು ಯಾರ ಅವತಾರ ಎಂದು ತಿಳಿದುಕೊಳ್ಳೋಣ. ದ್ವಾಪರಯುಗದಲ್ಲಿ ಶಂಕುಕರ್ಣ ಅನ್ನುವ ಒಬ್ಬರು ದೇವತೆ ಇದ್ದರು. ಅವರು ಭಕ್ತ ಪ್ರಹ್ಲಾದರ ಅವತಾರವನ್ನು ತೆಗೆದುಕೊಂಡರು. ಭಕ್ತ ಪ್ರಹ್ಲಾದರು ದೇವತೆ ಶಂಕುಕರ್ಣ ಅವರ ಮೊದಲನೇ ಅವತಾರ. ಭಕ್ತ ಪ್ರಹ್ಲಾದರ ಅವತಾರವೇ ಗುರು ರಾಘವೇಂದ್ರರು. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ, ಈ ಮಂತ್ರದಲ್ಲಿ ದಂತಿ ಅನ್ನುವ ಶಬ್ದ ಬಂದಿದೆ, ದಂತಿ ಎಂದರೇನು ಎಂದು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಡಿ ಆನೆ. ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ರೋಹನ್ ಎಸ್ ಗಾಣಿಗ. ರೋಹನ್ ಅವರೇ ಭಕ್ತಿ ಮಾಡುವುದನ್ನು ಮುಂದುವರಿಸಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ಇವತ್ತು ಯಾರ ಜಯಂತಿ? ಎ ಗಾಂಧೀಜಿಯವರ ಜಯಂತಿ, ಬಿ ಲಾಲ್ ಬಹದ್ದೂರ್ ಶಾಸ್ತ್ರಿಯವರ ಜಯಂತಿ, ಸಿ ನೇತಾಜಿ ಸುಭಾಷ್ ಚಂದ್ರ ಬೋಸ್ ಅವರ ಜಯಂತಿ, ಡಿ ಚಂದ್ರಶೇಖರ್ ಆಜಾದ್ ಅವರ ಜಯಂತಿ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಸದ್ಯ ಪುಣ್ಯವರ್ಧಕ ರಾಘವೇಂದ್ರ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಜೈ ರಾಯರೇ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ಇತಿ ಶ್ರೀ ರಾಘವೇಂದ್ರಸ್ಯ ಕವಚಂ ಪಾಪನಾಶನಂ ಸರ್ವವ್ಯಾಧಿಹರಂ ಸದ್ಯಃ ಪಾವನಂ ಪುಣ್ಯವರ್ಧನಂ ಪೂರ್ಣಾಯುಃ ಪೂರ್ಣಸಂಪತ್ತಿ ಭಕ್ತಿ ಜ್ಞಾನಾಭಿವೃದ್ಧಿಕೃತ್. ಇತಿ ಶ್ರೀ ರಾಘವೇಂದ್ರಸ್ಯ ಕವಚಂ ಪಾಪನಾಶನಂ ಸರ್ವವ್ಯಾಧಿಹರಂ ಸದ್ಯಃ ಪಾವನಂ ಪುಣ್ಯವರ್ಧನಂ ಪೂರ್ಣಾಯುಃ ಪೂರ್ಣಸಂಪತ್ತಿ ಭಕ್ತಿ ಜ್ಞಾನಾಭಿವೃದ್ಧಿಕೃತ್. ಇತಿ ಶ್ರೀ ರಾಘವೇಂದ್ರಸ್ಯ ಕವಚಂ ಪಾಪನಾಶನಂ ಸರ್ವವ್ಯಾಧಿಹರಂ ಸದ್ಯಃ ಪಾವನಂ ಪುಣ್ಯವರ್ಧನಂ ಪೂರ್ಣಾಯುಃ ಪೂರ್ಣಸಂಪತ್ತಿ ಭಕ್ತಿ ಜ್ಞಾನಾಭಿವೃದ್ಧಿಕೃತ್. ಇತಿ ಶ್ರೀ ರಾಘವೇಂದ್ರಸ್ಯ ಕವಚಂ ಪಾಪನಾಶನಂ ಸರ್ವವ್ಯಾಧಿಹರಂ ಸದ್ಯಃ ಪಾವನಂ ಪುಣ್ಯವರ್ಧನಂ ಪೂರ್ಣಾಯುಃ ಪೂರ್ಣಸಂಪತ್ತಿ ಭಕ್ತಿ ಜ್ಞಾನಾಭಿವೃದ್ಧಿಕೃತ್. ಇತಿ ಶ್ರೀ ರಾಘವೇಂದ್ರಸ್ಯ ಕವಚಂ ಪಾಪನಾಶನಂ ಸರ್ವವ್ಯಾಧಿಹರಂ ಸದ್ಯಃ ಪಾವನಂ ಪುಣ್ಯವರ್ಧನಂ ಪೂರ್ಣಾಯುಃ ಪೂರ್ಣಸಂಪತ್ತಿ ಭಕ್ತಿ ಜ್ಞಾನಾಭಿವೃದ್ಧಿಕೃತ್. ಇತಿ ಶ್ರೀ ರಾಘವೇಂದ್ರಸ್ಯ ಕವಚಂ ಪಾಪನಾಶನಂ ಸರ್ವವ್ಯಾಧಿಹರಂ ಸದ್ಯಃ ಪಾವನಂ ಪುಣ್ಯವರ್ಧನಂ ಪೂರ್ಣಾಯುಃ ಪೂರ್ಣಸಂಪತ್ತಿ ಭಕ್ತಿ ಜ್ಞಾನಾಭಿವೃದ್ಧಿಕೃತ್. ಇತಿ ಶ್ರೀ ರಾಘವೇಂದ್ರಸ್ಯ ಕವಚಂ ಪಾಪನಾಶನಂ ಸರ್ವವ್ಯಾಧಿಹರಂ ಸದ್ಯಃ ಪಾವನಂ ಪುಣ್ಯವರ್ಧನಂ ಪೂರ್ಣಾಯುಃ ಪೂರ್ಣಸಂಪತ್ತಿ ಭಕ್ತಿ ಜ್ಞಾನಾಭಿವೃದ್ಧಿಕೃತ್. ಇತಿ ಶ್ರೀ ರಾಘವೇಂದ್ರಸ್ಯ ಕವಚಂ ಪಾಪನಾಶನಂ ಸರ್ವವ್ಯಾಧಿಹರಂ ಸದ್ಯಃ ಪಾವನಂ ಪುಣ್ಯವರ್ಧನಂ ಪೂರ್ಣಾಯುಃ ಪೂರ್ಣಸಂಪತ್ತಿ ಭಕ್ತಿ ಜ್ಞಾನಾಭಿವೃದ್ಧಿಕೃತ್. ಇತಿ ಶ್ರೀ ರಾಘವೇಂದ್ರಸ್ಯ ಕವಚಂ ಪಾಪನಾಶನಂ ಸರ್ವವ್ಯಾಧಿಹರಂ ಸದ್ಯಃ ಪಾವನಂ ಪುಣ್ಯವರ್ಧನಂ ಪೂರ್ಣಾಯುಃ ಪೂರ್ಣಸಂಪತ್ತಿ ಭಕ್ತಿ ಜ್ಞಾನಾಭಿವೃದ್ಧಿಕೃತ್. इति श्रीराघवेन्द्रस्य कवचं पापनाशनं। सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनं सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनं सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनं सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनं सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनं सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनं सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनं सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनं सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनं सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनं सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनं सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनं सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनं सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनं सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनं सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनं सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनं सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनम्। सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनम्। सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनम्। सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनम्। सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनम्। सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनम्। सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनम्। सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनम्। सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनम्। सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनम्। सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनम्। सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनम्। सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनम्। सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनम्। सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनम्। सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनम्। सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनम्। सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनम्। सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनं सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनं सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनं सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनं सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनं सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनं सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनं सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनं सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनं सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनं सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनं सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनं सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनं सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनं सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनं सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनं सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनं सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनं। सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं। पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनं। सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं। पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनं। सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं। पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनं। सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं। पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनं। सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं। पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनं। सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं। पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनं। सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं। पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनं। सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं। पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनं। सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं। पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनं। सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं। पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनं। सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं। पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनं। सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं। पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनं। सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं। पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनं। सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं। पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनं। सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं। पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनं। सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं। पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनं। सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं। पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनं। सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं। पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनम्। सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनम्। सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनम्। सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनम्। सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनम्। सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनम्। सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनम्। सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनम्। सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनम्। सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनम्। सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनम्। सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनम्। सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनम्। सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनम्। सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनम्। सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनम्। सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनम्। सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनम्। सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनम्। सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनम्। सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनम्। सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनम्। सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनम्। सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनम्। सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनम्। सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनम्। सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनम्। सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्। इति श्रीराघवेन्द्रस्य कवचं पापनाशनम्। सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं पूर्णायुः पूर्णसम्पत्तिभक्तिज्ञानाभिवृद्धिकृत्।